ओं श्रीगुरुभ्यो नमः ॐ श्रीमात्रे नमः हरिः ॐ अथ गुरुप्रार्थना गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः नारायणसमारम्भां व्यासशङ्करमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् दक्षिणामूर्तिप्रार्थना निधये सर्वविद्यानां भिषजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः ॐ नमः प्रणवार्थाय शज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः अथ गणेशप्रार्थना शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं देव सर्वकार्येषु सर्वदा हयग्रीवस्तोत्रं ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिं आधारं सर्वविद्यानां हयग्रीवमुपास्महे श्रीलितात्रिपुरसुन्दरीदेवी प्रार्थना यत्रापि भोगो न च तत्र मोक्षः यत्रापि मोक्षो न च तत्र भोगः श्रीसुन्दरीसेवनतत्पराणां भोगश्च मोक्षश्च करस्त एव अथ श्रीलितात्रिपुरसुन्दरीदेवी ध्यानम् सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यमौलिस्फुरत्तारानायकशेखरां स्मितमुखीं मापीनवक्षोरुहां पाणिभ्यामलिपूर्णरत्नचषकं रक्तोत्पलं बिभ्रतीम् सौम्यां रत्नघटस्थरक्तचरणां परामम्बिकाम् अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानीम् ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसद्धेमपद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभेदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां संपत्दात्रत्रत्रत्रत्री सकुंकुमनालिकुंबिकूरीका क्षण सशरचापाशाकुश अशेषजनमोिनी अरुण मल्यभूषाबरां जपकुसुम्भासुरां जप विध तत्सत ओम ओं तत्सुरभ्यो नमः श्रीमात्रे नमः